श्री मातंगी कवचम सुमुखी कवचम। श्री पार्वती उवाच देवदेव महादेव सृष्टिसंहारकारक मातंग्याः कवचं ब्रूहि यदि स्नेहोऽस्ति ते मयि। शिव उवाच अत्यन्तगोपनं गुह्यं कवचं सर्वकामदं तव प्रीत्या मया ख्यातं नान्येषु कथ्यते शुभे। शपथं कुरु मे देवि यदि किञ्चित् प्रकाशसे अनया सदृशी विद्या न भूता न भविष्यति ध्यानं। शवासनां रक्तवस्त्रां युवतीं सर्वसिद्धिदम् एवं ध्यात्वा महादेवीं पठेत् कवचमुत्तमं कवचम्। उच्छिष्टं रक्षतु शिरः शिखां चंडालिनी ततः सुमुखी कवचं रक्षेत् देवी रक्षतु चक्षुषी। महापिशाचिनी पायान्नासिकां ह्रीं सदावतु टः पातु कंठदेशं मे टः पातु हृदयं तथा टो भुजौ बाहुमूले च सदा रक्षतु चंडिका ऐं च रक्षतु पादौ मे सौः कुक्षिं सर्वतः शिवा। ऐं ह्रीं कटिदेशं च आं ह्रीं सन्धिषु सर्वदा ज्येष्ठमातङ्गुलीर्मे अङ्गुल्यग्रे नमामि च। उच्छिष्टचाण्डाली मां पातु त्रैलोक्यस्य वशङ्करी शिवे स्वाहा शरीरं मे सर्वसौभाग्यदायिनी। उच्छिष्टचाण्डाली मातङ्गी सर्ववशङ्करी नामः स्वाहा स्तनद्वयं पातु सर्वशत्रुविनाशिनी। अत्यन्तगोपनं देवी देवैरपि सुदुर्लभं भ्रष्टेभ्यः साधकेभ्योऽपि द्रष्टव्यं न कदाचन। दत्तेन सिद्धिहानिः स्यात् सर्वथा न प्रकाश्यताम् उच्छिष्टेन बलिं तद्वा शनो वा मङ्गले निशि। रजस्वलाभगं स्पृष्ट्वा जपेन्मत्रं च साधकः रजस्वलायावस्त्रेण होमं कुर्यात् सदा सुधीः। सिद्धिविद्याहितो नास्ति नयमो नास्ति कश्चन 8सहस्रं जपेन्मत्रं दशांशं हवनादिकं। भूर्जपत्रे लिखित्वा च रक्तसूत्रेण वेष्टयेत् प्राणप्रतिष्ठा मन्त्रेण जीवन्यासं समाचरेत्। स्वर्णमध्ये तु संस्थाप्य धारयेत् दक्षिणे करे सर्वसिद्धिर्भवतेस्य अचिरात् पुत्रवान् भवेत्। स्त्रीभिर्वामकरे धार्यं बहुपुत्रा भवेत् तदा वन्द्या वा काकवन्द्या वा मृतवत्सा च साङ्गना जीवत्वा सा भवेत् सापि समृद्धिर्भवति ध्रुवं। शक्तिपूजां सदा कुर्याच्चि वा बलिं प्रदापयेत्। इदं कवचमज्ञात्वा मातङ्गियो जपेत् सदा तस्य सिद्धिर्न भवति पुरश्चरणलक्षतः इति श्रीरुद्रयामलतन्त्रे मातङ्गी सुमुखी कवचम्।